నారాయణీయం దశకం 90. భృగుమునిమోహిన్యంబరీషాదివృత్తే శ్వైతవహి మహత్వం సర్వసర్వాదిజైత్రం స్థితమిహ పరమాత్మన్నిష్కలార్వాగభిన్నం కిమపి యదవభాతం తత్తిరూపం తత్తవైవ మూర్తిత్రయేశ్వర సదాశివ పంచకం యత్ प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुः दाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकार चेष्टादिकं च तव शङ्कर नाम्नि मूर्तौ तञ्च त्रिमूर्त्यति गतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः संसन्त्युपासनविदो तदपि स्वतस्तु त्वद्रूपमेत्यति दृढं बहुनः प्रमाणम् श्रीशङ्करोऽपि भगवन् सकलेषु तावत् त्वामेव मानयति यौ न हि पक्षपाती त्वन्निष्टमेव स हि नाम सहस्रकादि व्याख्यात् भवत् स्तुतिपरच्च गतिं गतों ते मूर्तित्रयातिगमुवाच च मन्त्रशास्त्र स्यादौ कलाय सुषमं सकलेश्वरं त्वां ध्यानञ्च निष्कलमसौ प्रणवे खलुक्त्वा त्वामेव तत्र सकलं निजगादनान्यं समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागतः परं पदं ते कथितं नक्सूलिनः यद्ब्राह्मकल्पैः भागवत द्वितीय स्कन्दोदितं वपुरनावृतमीशदात्रे तस्यैव नाम हरीश्वर मुखं जगाद श्रीमाधव शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवानधिकारी हेतोः स्कन्दादिकेषु तव हानिवचोद्वादैः भूतार्धकीर्तिरनुवादविरुद्धवादौ त्रेधार्धवादगतयः खलु रोचनार्धाः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादाः त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषापि विभो मयोक्तं तन्मन्त्रशास्त्रवचनाद्यपि दृष्टमेव व्यासोक्तिसारमय भागवतोपगीता क्लेशान् विदूय कुरु भक्तिभरं परात्मन् नारायण अखिल गुरो भगवन् नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।